गुरुभ्यो नमः। हरिः ओम्। वन्दे तं त्वासुपूर्ण वन्दे तं त्वासुपूर्ण वन्दे तं त्वासुपूर्ण प्रमतिमनुदिना प्रमतिमनुदिना वन्दे तं त्वासुपूर्ण प्रमतिमनुदिना वन्दे तं त्वासुपूर्ण प्रमतिमनुदिना वन्दे तं त्वासुपूर्ण प्रमतिमनुदिना वन्दे तं त्वासुपूर्ण प्रमतिमनुदिना वन्दे त्वं त्वासुपूर्ण प्रमतिमनुदिना वन्दे तं त्वासुपूर्ण प्रमतिमनुदिना सेवितं देववृन्दैः सेवितं देववृन्दैः सेवितं देववृन्दैः वन्दे तं त्वासुपूर्ण प्रमतिमनुदिना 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 सेवितं देववृन्दैः वन्दे वन्दारुमीशे वन्दे वन्दारुमीशे वन्दे वन्दारुमीशे श्रिय उत नियतं श्रिय उत नियतं वन्दे वन्दारुमीशे श्रिय उत नियतं वन्दे वन्दारुमीशे श्रिय उत नियतं वन्दे वन्दारुमीशे श्रिय उत नियतं श्रीमदानन्दतीर्थं श्रीमदानन्दतीर्थं वन्दे वन्दारुमीशे श्रिय उत नियतं श्रीमदानन्दतीर्थं वन्दे वन्दारुमीशे श्रिय उत नियतं श्रीमदानन्दतीर्थं वन्दे वन्दारुमीशे श्रिय उत नियतं श्रीमदानन्दतीर्थं वन्दे मन्दाकिनीसत् वन्दे मन्दाकिनीसत् वन्दे मन्दाकिनीसत् सरिदमलजला सरिदमलजला वन्दे मन्दाकिनीसत् सरिदमलजला वन्दे मन्दाकिनीसत् सरिदमलजला वन्दे मन्दाकिनीसत् सरिदमलजला सेकसाधिक्यसङ्गं सेकसाधिक्यसङ्गं वन्दे मन्दाकिनीसत् सरिदमलजला सेकसाधिक्यसङ्गं वन्दे मन्दाकिनीसत् सरिदमलजला सेकसाधिक्यसङ्गं वन्दे मन्दाकिनीसत् सरिदमलजला सेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या वन्देऽहं देवभक्त्या वन्देऽहं देवभक्त्या भवभयदहनं भवभयदहनं वन्देऽहं देवभक्त्या भवभयदहनं वन्देऽहं देवभक्त्या भवभयदहनं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तं सज्जनान्मोदयन्तं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान् मोदयन्तं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तं वन्दे तं
वासुपूर्णप्रमतिमनुदिना सेवितं देववृन्दैः वन्दे वन्दारुमीशे श्रियमुत नियतं श्रीमदानन्दतीर्थम् वन्दे मन्दाकिनी सत्सरिदमलजलासेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तम् वन्दे तन्त्वा सुपूर्णप्रमतिमनुदिना सेवितं देववृन्दैः वन्दे मन्दारुमीशे श्रियउतनियतं श्रीमदानन्दतीर्थम् वन्दे मन्दाकिनी सत्सरिदमलजलासेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तम् वन्दे तं त्वा सुपूर्णप्रमतिमनुदिना सेवितं प्रमतिमनुदिना वन्दे तं त्वा सुपूर्णप्रमतिमनुदिना सेवितं देववृन्दैः वन्दे वन्दारुमीशे श्रियउतनियतं श्रीमदानन्दतीर्थम् वन्दे मन्दाकिनी सत्सरिदमलजलासेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तम् वन्दे तन्त्वा सुपूर्णप्रमतिमनुदिना सेवितं देववृन्दैः वन्दे वन्दारुमीशे श्रियउतनियतं श्रीमदानन्दतीर्थम् वन्दे मन्दाकिनी सत्सरिदमलजलासेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तम् श्रीकृष्णार्पणमस्तु।